संस्कृतमित्राणि अहमस्मि मुर्शिदाबाद जनपदस्य पञ्चवटीग्रामतः भवतां संस्कृतमित्र सुमन्तः। अद्य अहं UGC नेट् WB सेट् WBSS मध्ये यादृशाः प्रश्नाः भवन्ति रामायणं महाभारतपुराणादिग्रन्थात् तादृशान् प्रश्नान् अद्य वयं चर्चयामः। तर्हि कुतो विलम्बः, आगच्छन्तु वयं चर्चां कुर्मः। वस्तुनिष्ठ प्रश्नोत्तर। रामायणम् आश्रिता यस्य कथा अस्ति कुन्दमाला, रत्नावली, मालविकाग्निमित्रं, पञ्चरात्रम्। अत्र उत्तरं भवति कुन्दमाला इति। ऋष्यशृङ्गमुनेः चरितं कस्मिन् काण्डे वर्णितं? ऋष्यशृङ्गमुनेः चरितं कस्मिन् काण्डे वर्णितं? नाम रामायणस्य कस्मिन् काण्डे वर्णितं? अयोध्याकाण्डे, बालकाण्डे, सुन्दरकाण्डे, अरण्यकाण्डे। एतस्य उत्तरं भवति बालकाण्डे इति। अग्रिमप्रश्नं पश्यामः वयं। कीचकस्य वधं महाभारतस्य कस्मिन् पर्वणि उपवर्णितम्? उद्योगपर्वणि, शल्यपर्वणि, विराटपर्वणि, द्रोणपर्वणि। कीचकस्य वधं महाभारतस्य विराटपर्वणि अस्ति। तर्हि उत्तरं भवति विराटपर्वणि। इदानीं वयं पश्यामः रावणासुरात् सीतायाः विमुक्तिः अनया स्वप्ने दृष्टा। मन्दोदर्या, तारया, कैकेय्या, त्रिजटाया। रावणात् सीतायाः विमुक्तिः अनया स्वप्ने दृष्टा, नाम का दृष्टवती स्वप्ने रावणात् सीतायाः मुक्ति भवति इति। अत्र उत्तरं भवति त्रिजटाया, नाम त्रिजटा दृष्टवती। रावणासुरात् सीतायाः मुक्तिः भवति इति त्रिजटा दृष्टवती। अग्रिमप्रश्नं वयं पश्यामः। यस्य कथा रामायणाश्रिता नास्ति? रामायण आश्रिता नास्ति, नाम रामायणात् कथावस्तु न स्वीकृतं। मृच्छकटिकं, महावीरचरितम्, अभिषेकनाटकम् अथवा उत्तररामचरितं। तर्हि अत्र उत्तरं भवति यस्य कथा रामायणाश्रिता नास्ति। महावीरचरितं रामायणाश्रिता अस्ति, अभिषेकनाटकं रामायणाश्रिता अस्ति, उत्तररामचरितमपि रामायणाश्रिता अस्ति। उत्तरं भवति मृच्छकटिकं रामायणाश्रिता नास्ति इति। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः इत्युक्तिः गीतायाः कतमो अध्याये वर्तते? प्रथमाध्याये, तृतीयाध्याये, चतुर्थाध्याये, द्वितीयाध्याये। तर्हि स्वधर्मे निधनं श्रेयः अर्थात् भगवान् श्रीकृष्णः अर्जुनं प्रति वदति स्वधर्मे निधनं श्रेयः परधर्मः भयावहः। स्वधर्मं पालनं कृत्वा स्वधर्मे एव निधनम् उत्तमः इति श्रीकृष्णः बोधयति अर्जुनम् इति उक्ति अस्ति तृतीयाध्याये। तर्हि उत्तरं भवति तृतीयाध्याये। इदानीं वयं पश्यामः महाभारते नलोपाख्यानां कस्मिन् पर्वणि? महाभारते विभिन्नानि आख्यानानि वर्तन्ते। महाभारते नल उपाख्यानं कस्मिन् पर्वणि? नाम नलदमयन्ती कथा यस्मिन् उपाख्याने अस्ति। तर्हि नलोपाख्यानं कस्मिन् पर्वणि वर्तते? नाम अस्ति आदिपर्वणि, वनपर्वणि, कर्णपर्वणि, वनपर्वणि, अनुशासनपर्वणि। उत्तरं भवति वनपर्वणि। नलोपाख्यान महाभारतस्य वनपर्वणि अस्ति। पुनः वयं पश्यामः
महाभारते शिशुपालवधवृत्तान्तः कस्मिन् पर्वणि वर्तते? महाभारते शिशुपालवधवृत्तान्तः कस्मिन् पर्वणि वर्तते? वनपर्वणि, भीष्मपर्वणि, विराटपर्वणि, सभापर्वणि। वयं सर्वे जानीमः एव महाभारते शिशुपालवधवृत्तान्तः सभापर्वणि वर्तते। अग्रिमप्रश्नं पश्यामः। रामायणे शबरिवृत्तान्तः कस्मिन् काण्डे अस्ति? रामायणे शबरिवृत्तान्तः कस्मिन् काण्डे अस्ति? अयोध्याकाण्डे, अरण्यकाण्डे, किष्किन्धाकाण्डे, सुन्दरकाण्डे। वयं जानीमः एव ये शबरिवृत्तान्तवर्णनापर्यन्तं नाम शबरी माता आसीत् तस्याः सर्गगमनपर्यन्तम् एव अरण्यकाण्डे वर्णना अस्ति। चित्रकूटपर्वतः शबरी सर्गारोहणपर्यन्तं वर्णनम् अरण्यकाण्डे अस्ति। अतः एतस्य उत्तरं भवति अरण्यकाण्डे। शबरिवृत्तान्तः कस्मिन् काण्डे अस्ति? अरण्यकाण्डे अस्ति। अग्रिमप्रश्नं पश्यामः वयं। रामायणे कस्मिन् काण्डे अहल्याशापविमोचनवृत्तान्तो अस्ति? अयोध्याकाण्डे, अरण्यकाण्डे, बालकाण्डे, सुन्दरकाण्डे। रामायणे कस्मिन् काण्डे अहल्याशापविमोचनवृत्तान्त अस्ति? एतस्य वृत्तान्त अस्ति बालकाण्डे। अहल्याशापविमोचनवृत्तान्त बालकाण्डे अस्ति। पुनः वयम् अग्रे सरामः। सुलभाः पुरुषा राजन् सततं प्रियवादिनः अप्रियस्य तु पथ्यस्य वक्ता श्रोता च दुर्लभः। श्लोकम् अमुं रावणासुरात् श्लोकम् अमुं रावणासुरं प्रति कः उक्तवान्? नाम अमुं श्लोकं रावणासुरस्य कृते कः उक्तवान् इति। तर्हि श्लोकस्य अर्थः कः अस्ति ज्ञातव्यः अस्ति अस्माभिः। सुलभाः पुरुषा राजन् सततं प्रियवादिनः अर्थात् हे राजन् सुलभाः सततं प्रियवादिनः प्रियवक्तारः प्रियं वदति यः एतादृशः जनाः सुलभाः सन्ति। एतादृशाः जनाः सर्वत्र लभ्यन्ते। परन्तु अप्रियस्य तु पथ्यस्य वक्ता श्रोता च दुर्लभः। नाम यः अप्रियः भवति, नाम यस्य वचनम् अप्रियं भवति परन्तु पथ्यवत् कार्यं करोति, औषधवत् कार्यं करोति, एतादृशः वक्ता श्रोता उभौ एव दुर्लभौ। वक्तापि न मिलति, श्रोतापि न मिलति, अप्रियं वदति परन्तु औषधवत् कार्यं करोति एवं वदति। तर्हि एताम् उक्तिं नाम एनं श्लोकं कः उक्तवान्? रावणं प्रति कः उक्तवान्? कुम्भकर्णः, सुग्रीवः, विभीषणः, मारीचः। तर्हि उत्तरं भवति मारीचः। पुनः उत्तरं विभीषणः अपि भवति। नाम विभीषणः अपि एकवारम् उक्तवान् आसीत्, मारीचः अपि एकवारम् उक्तवान् आसीत्। परन्तु अत्र यदि विभीषणः मारीचः भवति तर्हि मारीचं वयम् उत्तरं कुर्मः। यदि केवलं विभीषणः भवति तर्हि विभीषणं कुर्मः, केवलं मारीचः भवति चेत् मारीचः एव। परन्तु विभीषणः मारीचः भवति चेत् मारीचम् उत्तरं वयं स्थापयामः। किमर्थं? तत्र UGC नेट् मध्ये यदि उभौ एव भवतः तर्हि मारीचः एव उत्तमं समीचीनं ते स्थापयन्ति इति। अग्रिमप्रश्नं वयं पश्यामः। रासपञ्चाध्यायी वर्तते विष्णुपुराणे, ब्रह्मपुराणे, श्रीमद्भागवतपुराणे, ब्रह्मवैवर्तपुराणे। रासपञ्चाध्यायी वर्तते श्रीमद्भागवतपुराणे। तीर्थानां सविस्तरं वर्णनम् उपलभ्यते। तीर्थानां सविस्तरं वर्णनम् उपलभ्यते मत्स्यपुराणे, वायुपुराणे, शिवपुराणे, स्कन्दपुराणे।
तीर्थानां सविस्तरं वर्णनम् उपलभ्यते स्कन्दपुराणे। उत्तरं भवति स्कन्दपुराणे। पुनः किञ्चित् भिन्नप्रकाराः प्रश्नाः अपि भवन्ति। यथा एवं रूपेण UGC नेट् NTA नेट् मध्ये आगच्छति, एषु किं काण्डं रामायणे नास्ति। अहं पूर्वस्मिन् पाठे उक्तवान्, ये काण्डं यदस्ति, काण्डाः ये सन्ति तान् वयं क्रमानुसारं पठामः। नाम एतादृशाः प्रश्नाः अपि आगच्छन्ति तदर्थम्। एषु किं काण्डं रामायणे नास्ति? किष्किन्धाकाण्डं, सीताकाण्डं, बालकाण्डं, युद्धकाण्डं। तर्हि वयं यदि सप्तकाण्डानां नामानि जानीमः तर्हि एतत् कर्तुं शक्ष्यामः। सीताकाण्डम् इति उत्तरं भवति। सीताकाण्डं रामायणे नास्ति। किष्किन्धाकाण्डम् अस्ति, बालकाण्डम् अस्ति, युद्धकाण्डम् अस्ति। अस्य महापुराणेषु गणनं नास्ति। महापुराणेषु गणनं नास्ति। पूर्वस्मिन् पाठे वयं पठितवन्तः। नाम कानि कानि महापुराणानि सन्ति। महापुराणानां नामानि यदि वयं जानीमः तर्हि वयम् अत्र वक्तुं शक्नुमः अस्य महापुराणेषु गणनं नास्ति। पद्मपुराणस्य, ब्रह्मपुराणस्य, विष्णुपुराणस्य, आदित्यपुराणस्य महापुराणेषु गणनं नास्ति। आदित्यपुराणस्य उत्तरं भवति आदित्यपुराणस्य। नाम पद्मपुराणस्य, ब्रह्मपुराणस्य, विष्णुपुराणस्य गणनं तु महापुराणेषु अस्ति एव। अतः अत्र आदित्यपुराणस्य गणनं नास्ति इति वयं वक्तुं शक्नुमः। एषु किम् उपपुराणं न भवति? एषु किम् उपपुराणं न भवति? कूर्मपुराणं, साम्बपुराणं, नृसिंहपुराणं, कालिकापुराणम्। एषु किम् उपपुराणं न भवति? एषु कूर्मपुराणं, साम्बपुराणं, नृसिंहपुराणं, कालिकापुराणं। तर्हि वयं जानीमः उपपुराणं, महापुराणं जानीमः। अत्र कूर्मपुराणमस्ति महापुराणम्। अतः कूर्मपुराणम् उपपुराणं न भवति। उत्तरं भवति कूर्मपुराणम्। उत्तरं कूर्मपुराणम् इति। अत्र उत्तरं भवति कूर्मपुराणम्। अग्रिमप्रश्नं वयं पश्यामः। एषु किं पर्व महाभारते नास्ति? मौसलपर्व, कुन्तीपर्व, शान्तिपर्व, उद्योगपर्व। एषु किं पर्व महाभारते नास्ति? मौसलपर्व, कुन्तीपर्व, शान्तिपर्व, उद्योगपर्व। वयं जानीमः 18 पर्वाणि महाभारते सन्ति। यदि वयं तेषां नामानि जानीमः तर्हि कष्टं नास्ति। अतः एषु वयं जानीमः कुन्तीपर्व महाभारते नास्ति। उत्तरं भवति कुन्तीपर्व महाभारते नास्ति। श्रीमद्भगवद्गीतायां कर्मयोगः कतमो अध्यायः? श्रीमद्भगवद्गीतायां कर्मयोगः कतमो अध्यायः? यदि वयं गीतायाः 18 अध्यायानां नामानि जानीमः तर्हि सरलं। द्वितीयाध्यायः, तृतीयाध्यायः, चतुर्थाध्यायः, पञ्चमाध्यायः। अत्र कर्मयोगः अस्ति तृतीयाध्यायस्य नाम। तृतीयाध्यायः कर्मयोगः। एषु किं रामायणाश्रितं न भवति? पञ्चरात्रम्, उत्तररामचरितं, महानाटकं, रघुवंशं। तर्हि पञ्चरात्रं तु वयं जानीमः महाभारताश्रितमस्ति। पुनः रघुवंशं जानीमः वयं रामायण आश्रितमस्ति। महानाटकं रामायण आश्रितमस्ति। उत्तररामचरितं रामायणम् आश्रितमस्ति। अतः पञ्चरात्रम् उत्तरं भवति महाभारताश्रितम् अस्ति, रामायणाश्रितं नास्ति। एषु किं पर्व महाभारते नास्ति? सभापर्व, भीमपर्व, वनपर्व, शल्यपर्व। वयं जानीमः एव भीमपर्व महाभारते नास्ति। तर्हि भीमपर्वः भवति उत्तरं। पुनः वयम् अग्रिमप्रश्नं पश्यामः। एषु किं रामायणाश्रितं न भवति? एषु किं रामायणाश्रितं भवति? एषु किं रामायणाश्रितं भवति? नैषधीयचरितं,
किरातार्जुनीयं शिशुपालवधं रघुवंशं वयं जानीमः नैषच्चरितं महाभारताश्रितं किरातार्जुनीयं महाभारताश्रितं शिशुपालवधं महाभारताश्रितं तर्हि रामायणाश्रितं भवति रघुवंशम् एषु किं पर्व महाभारते नास्ति द्रोणपर्व भीष्मपर्व युधिष्ठिरपर्व शल्यपर्व अत्रापि वयं जानीमः युधिष्ठिरपर्व महाभारते नास्ति तर्हि उत्तरं भवति युधिष्ठिरपर्व द्रोणपर्व अस्ति भीष्मपर्व अस्ति शल्यपर्व अस्ति महाभारताश्रितं न भवति महाभारताश्रितं न भवति वेनिसंहारं दूतवाक्यं मध्यमव्ययोगः अभिषेकनाटकं महाभारताश्रितं न भवति वेनिसंहारं महाभारताश्रितं दूतवाक्यं महाभारताश्रितं मध्यमव्ययोगः महाभारताश्रितं तर्हि अभिषेकनाटकम् उत्तरं भवति अत्र अभिषेकनाटकं महाभारताश्रितं नास्ति रामायणाश्रितम् अस्ति ज्ञानविज्ञानयोगः श्रीमद्भगवद्गीतायां कतमो अध्यायः ज्ञानविज्ञानयोगः श्रीमद्भगवद्गीतायां कतम अध्यायः द्वितीयाध्यायः तृतीयाध्यायः पञ्चमाध्यायः सप्तमाध्यायः वयं जानीमः साङ्ख्ययोगः अस्ति द्वितीयाध्यायस्य नाम तृतीयाध्यायस्य नाम अस्ति कर्मयोगः पूर्वे पठितवन्तः अतः सप्तमाध्यायः अस्ति ज्ञानविज्ञानयोगः गीतायां कतमो अध्यायः सप्तमो अध्यायः उत्तरं पुनः वयम् अग्रे पश्यामः यस्य कथा रामायण आश्रिता नास्ति रघुवंशं रघुवंशस्य भट्टिकाव्यस्य जानकीहरणस्य किरातार्जुनीयस्य रामायण आश्रिता नास्ति रघुवंशं जानीमः वयं रामायणाश्रिता अस्ति भट्टिकाव्यस्य अपि रामायणाश्रिता अस्ति नाम भट्टिकाव्यस्य अपरं नाम अस्ति रावणवधकाव्यं जानकीहरणं तु नाम श्रुत्वा एव वयं ज्ञातुं शक्नुमः यत् रामायणाश्रिता एव अस्ति तर्हि उत्तरं भवति किरातार्जुनीयं जय इति कस्य महाकाव्यस्य नामान्तरं वयं पूर्वस्मिन् पाठे पठितवन्तः महाभारतस्य स्तरत्रयं भवति जय भारत महाभारतम् अतः ततः एव ज्ञातुं शक्नुमः वयं जय इति कस्य महाकाव्यस्य नामान्तरं महाभारतस्य नामान्तरं महाभारतस्य नामान्तरं भवति जय रामायणस्य न भवति रघुवंशस्य न भवति शिशुपालवधस्य अपि न भवति तर्हि उत्तरं महाभारतं सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च इत्यादि उक्तिः केन सम्बद्धा सर्गश्च प्रतिसर्गश्च वंश मन्वन्तराणि च इत्यादि उक्तिः केन सम्बद्धा वयं जानीमः एव सर्गश्च प्रतिसर्गश्च वंश मन्वन्तराणि च पुराणस्य लक्षणमस्ति अतः वेदलक्षणेन सम्बद्धा न ज्योतिषलक्षणेन सम्बद्धा न महाकाव्यलक्षणेन सम्बद्धा न तर्हि पुराणलक्षणेन सम्बद्धा उत्तरम् अग्रिमप्रश्नं पश्यामः मौर्यवंशराजानां चरितं कस्मिन् पुराणे वर्णितम् मौर्यवंशराजानां चरितं कस्मिन् पुराणे वर्णितं पूर्वस्मिन् पाठे वयं पठितवन्तः वायुपुराणे अपि न वराहपुराणे अपि न वामनपुराणे अपि न उत्तरं भवति विष्णुपुराणे पुनः पश्यामः कस्मिन् पुराणे काव्यशास्त्रसम्बन्धी विषयाः सर्वे उट्टङ्किताः वर्तन्ते एतदपि वयं पूर्वस्मिन् पाठे पठितवन्तः अग्निपुराणे काव्यशास्त्रसम्बन्धिविषयाः सर्वे उट्टङ्किताः वर्तन्ते तर्हि उत्तरं भवति अग्निपुराणे अग्रिमप्रश्नं पुनः पश्यामः वयं संस्कृतसाहित्ये किं काव्यम् आदिकाव्यं कथ्यते वयं सर्वे जानीमः एव संस्कृतसाहित्ये रामायणम् आदिकाव्यं कथ्यते तर्हि आप्शन् पश्यामः अत्र किम् अस्ति श्रीमद्भागवतं न श्रीमद्रामायणम् अस्ति एव तर्हि श्रीमद्रामायणम् एव उत्तरं भवति तथापि एकवारं सर्वं पश्यामः श्रीमद्भगवद्गीता न श्रीमद्महाभारतं न आदिकाव्यं श्रीमद्रामायणं वाल्मीकिरामायणं कीदृशं ग्रन्थम् अस्ति चम्पूकाव्यं महाकाव्यं खण्डकाव्यं गीतिकाव्यम् अत्र वयं सर्वे जानीमः एव वाल्मीकिरामायणं कीदृशं ग्रन्थमस्ति महाकाव्यम्
अग्रिमप्रश्नं पश्यामः। आर्षकाव्यम् अस्ति, अत्र विन्दि मिस्टेक् अभवत्। आर्षकाव्यम् अस्ति भागवतपुराणं, रघुवंशं, रामायणम्, उत्तररामचरितं। वयं जानीमः एव आर्षकाव्यं रामायणम् अस्ति, अत्र संशयः न करणीयः अस्ति। पुनः पश्यामः। हनुमतो लङ्कायात्रा कस्मिन् काण्डे वर्णिता? हनुमतः लङ्कायात्रा कस्मिन् काण्डे वर्णिता? अरण्यकाण्डे, सुन्दरकाण्डे, युद्धकाण्डे, लङ्काकाण्डे। हनुमतः लङ्कायात्रा सुन्दरकाण्डे वर्णिता अस्ति। अरण्यकाण्डे नास्ति, युद्धकाण्डे अपि नास्ति, लङ्काकाण्डे अपि नास्ति। यात्रावर्णना सुन्दरकाण्डे अस्ति। रामायणकाव्यस्य रचनाकालः अस्ति त्रेतायुगं, दापरयुगं, सत्ययुगं, कलियुगम्। अत्रापि वयं जानीमः उत्तरमेव त्रेतायुगम्। अग्रिमप्रश्नं पश्यामः वयम्। रामायणकाव्यस्य रचनाकालः तु जातः। महर्षिवाल्मीकिना रामायणं वर्णितं। महर्षिवाल्मीकिना रामायणं वर्णितं किष्किन्धाकाण्डं यावत्, युद्धकाण्ड यावत्, सुन्दरकाण्ड यावत्, उत्तरकाण्ड यावत्। तर्हि वयम् एतद् लिखामः युद्धकाण्ड यावत्। किं लिखामः? उत्तरं भवति युद्धकाण्डं यावत्। यद्यपि वयं जानीमः, व्यक्तिगत अस्माकं चिन्तनं भवितुमर्हति ये सम्पूर्णं रामायणमेव वाल्मीकिना एव वर्णितं, परन्तु यदा समालोचकैः यथा उक्तवन्तः समालोचनं कृत्वा तदेव अस्माभिः अत्र लेखनीयम् अस्ति। अतः युद्धकाण्डं यावत् वयम् अत्र उत्तरं कुर्मः। अग्रिमप्रश्नं। रामायणं भाषायां लिखितं, वैदिकभाषायां, संस्कृतभाषायां, प्राकृतभाषायाम्, अपभ्रंशभाषायां। रामायणम् उत्तरं भवति संस्कृतभाषायां, वयं जानीमः उत्तरं संस्कृतभाषायाम्। आदिकाव्ये सर्गसङ्ख्या अस्ति। आदिकाव्ये सर्गसङ्ख्या अस्ति 400, 500, 600, 700। वयं जानीमः आदिकाव्यम् अस्ति रामायणं। तर्हि रामायणे सर्गसङ्ख्या अस्ति, पूर्वस्मिन् पाठे वयं पठितवन्तः 500, अतः उत्तरं भवति 500। जटायुरावणयुद्धं रामायणस्य कस्मिन् काण्डे? जटायुरावणयुद्धं रामायणस्य कस्मिन् काण्डे अस्ति वा कस्मिन् काण्डे वर्तते? अरण्यकाण्डे, सुन्दरकाण्डे, किष्किन्धाकाण्डे, उत्तरकाण्डे। वयं जानीमः एव एतत् सर्वम् अरण्यकाण्डे अभवत्, अतः उत्तरं भवति अरण्यकाण्डे। तर्हि पुनः अग्रिमप्रश्नं पश्यामः वयम्। रामायणे हनुमतः अङ्गुलीयकप्रदानवृत्तान्तः कस्मिन् काण्डे वर्तते? रामायणे हनुमतः अङ्गुलीयकप्रदानवृत्तान्तः कस्मिन् काण्डे वर्तते? सुन्दरकाण्डे, अरण्यकाण्डे, किष्किन्धाकाण्डे, उत्तरकाण्डे। अत्र उत्तरं भवति सुन्दरकाण्डे। किमर्थं? लङ्का गमन आरभ्य युद्धपर्यन्तं सुन्दरकाण्डे एव वर्णनम् अस्ति, अतः हनुमतः अङ्गुलीयकप्रदानवृत्तान्तः सुन्दरकाण्डे अस्ति। वालीवध रामायणे कस्मिन् काण्डे? वालीवध रामायणे कस्मिन् काण्डे? वयं जानीमः सर्वे, सुन्दरकाण्डे तु नास्ति। किष्किन्धाकाण्डे, अरण्यकाण्डे, बालकाण्डे अपि नास्ति, अरण्यकाण्डे अपि नास्ति। नाम सीतायाः अन्वेषणं कुर्वन् रामः यदा भ्रमणं कुर्वन् आसीत् तदा वालीवधस्य घटना तत्रैव अस्ति, अतः उत्तरं भवति किष्किन्धाकाण्डे। अग्रिमप्रश्नं वयं पश्यामः। रामायणे गङ्गावतरणकथा कुत्र वर्णिता? यद्यपि रामायणे अत्र यत् चरित्राणि भवन्ति तैः सह सम्बन्धिता नास्ति, अतः एव वयम् एतत् कदाचित् विस्मरामः, परन्तु सम्यक् रूपेण यदि किञ्चित् विचिन्त्य स्मरणं कर्तुं चेष्टां कुर्मः तर्हि विस्मरणं न भवति इति। रामायणे गङ्गावतरणकथा कुत्र वर्णिता?
अत्र अयोध्याकाण्डे न, सुन्दरकाण्डे अपि न, अरण्यकाण्डे अपि न, तर्हि उत्तरं भवति बालकाण्डे। पुनः वयम् अग्रिमप्रश्नं पश्यामः। वाल्मीकिरामायणानुसारं दशरथस्य पुत्रैष्ठियज्ञे पुरोहितः आसीत्। वाल्मीकिरामायणानुसारं दशरथस्य पुत्रैष्ठियज्ञे पुरोहितः आसीत् वसिष्ठः, भरद्वाजः, विश्वामित्रः, ऋष्यशृङ्गः। अत्र वयं कदाचित् विश्वामित्रं कुर्मः, परन्तु विश्वामित्रः न भवति, ऋष्यशृङ्गमुनिः भवति। पुत्रैष्ठियज्ञे पुरोहितः आसीत् ऋष्यशृङ्गः। अग्रिमप्रश्नं पश्यामः। वाल्मीकिरामायणानुसारं सम्मुखः केन मारितः? वयं सर्वे जानीमः एव, रामेण मारितः। सम्मुखं कः मारितवान्? रामेण, अर्थात् रामः मारितवान्। उत्तरं भवति रामेण। केन मारितः? रामेण मारितः। लक्ष्मणेन न, परशुरामेण न, भरतेन अपि न। अश्वमेधयज्ञवर्णनं रामायणस्य कस्मिन् काण्डे वर्तते? बालकाण्डे, सुन्दरकाण्डे, उत्तरकाण्डे, अयोध्याकाण्डे। अत्र अश्वमेधयज्ञस्य वर्णनमस्ति उत्तरकाण्डे। उत्तरं भवति उत्तरकाण्डे। इदानीं पुनः वयं पश्यामः। नाहं जानामि केयूरे, नाहं जानामि कुण्डले, नुपुरे त्वं जानामि, नुपुरे त्वं जानामि नित्यं पादाभिवन्दनात्। नाहं जानामि केयूरे, नाहं जानामि कुण्डले, नुपुरे त्वं जानामि नित्यं पादाभिवन्दनात्। कस्य इयमुक्तिः? तर्हि एतस्य श्लोकस्य आदौ अर्थः कः अस्ति ज्ञातव्यः अस्ति। नाहं जानामि केयूरे नाम अहं भवतां नाम यः वदति अहं न जानामि केयूरे, अलङ्कारविषये अहं किमपि न जानामि। नाम अलङ्कारं यद् दर्शयति न, कर्णाभरणं, नासिकाभरणम्, एतस्मिन् विषये न जानामि। नाहं जानामि कुण्डले, कर्णाभरणं भवति, तर्हि कुण्डले अपि अहं न जानामि। नूपुरे त्वं जानामि नित्यं पादाभिवन्दनात्। नूपुरे अहं जानामि। किमर्थं जानामि नूपुरे? नाम नित्यं पादाभिवन्दनात्। अहं नित्यं पादस्य अभिवन्दनात्, पादा अभिनन्दनात्, अर्थात् पादस्य अभिवन्दनं करोमि स्म। तदर्थमेव अहं नूपुरविषये सम्यक् जानामि। तर्हि कः उक्तवान् एषः? अत्र आप्शन् पश्यामः वयं। लक्ष्मणस्य, रामस्य, सुग्रीवस्य, रावणस्य। अत्र उक्तिः अस्ति लक्ष्मणस्य। कस्य उक्ति भवति? उक्ति भवति लक्ष्मणस्य। नाम लक्ष्मणस्य कृते यदा सुग्रीवः अलङ्कारं दर्शयति, एतान् अलङ्कारान् दर्शयति, नाम नासिकाभरणं, कुण्डलाभरणं, कर्णाभरणम्, एतत् सर्वं नूपुराभरणं यदा दर्शयति, तदा उक्तवान् लक्ष्मणः, नाहं जानामि केयूरे, नाहं जानामि कुण्डले, नुपुरे त्वं जानामि नित्यं पादाभिवन्दनात्। नाम लक्ष्मणः एव उक्तवान्। तर्हि कस्य इयमुक्ति? लक्ष्मणस्य। अग्रिमप्रश्नं। महर्षि वेदव्यासः कतिभिः वर्षैः महाभारतं कृतवान्? अत्र उत्तरं भवति त्रिभिः वर्षैः महाभारतं रचितवान् महर्षि वेदव्यासः। पुनः वयम् अग्रिमप्रश्नं पश्यामः। जय इति कस्य महाकाव्यस्य नामान्तरं? वयं तु जानीमः एव, जय महाभारतस्य स्तरत्रयम् अस्ति इति। तर्हि जय इति कस्य महाकाव्यस्य नामान्तरं? जय इति कस्य महाकाव्यस्य नामान्तरम्? उत्तरं भवति महाभारतस्य। महाभारतस्य कः क्रमः? अत्रापि वयं जानीमः, जय भारतं महाभारतम्, अतः किमपि द्रष्टव्यमेव नास्ति। अत्र जय भारतं महाभारतम् उत्तरं भवति क्रमः महाभारतस्य।
चातुर्वर्णं मया सृष्टं गुणकर्मविभागशः इति उक्तम्। अर्थशास्त्रे रामायणे याज्ञवल्क्यस्मृतौ महाभारते वयं जानीमः इति उक्ति अस्ति भगवान् श्रीकृष्णस्य गीतायाम् उक्तवान् आसीत् चातुर्वर्णं मया सृष्टं गुणकर्मविभागशः। परन्तु अत्र गीता तु आप्षन् मध्ये नास्ति कुत्रापि। अर्थशास्त्रे रामायणे याज्ञवल्क्यस्मृतौ महाभारते, तर्हि गीता तु महाभारतस्यैव अन्तर्गता अस्ति। महाभारते भीष्मपर्व एव गीता अस्ति, पूर्वस्मिन् पाठे वयं पठितवन्तः। अतः उत्तरं भवति महाभारते। पुनः अग्रिमप्रश्नं वयं पश्यामः। अष्टसहस्रश्लोकात्मकस्य भारतस्य नाम किम्? वयं तु पूर्वस्मिन् पाठे पठितवन्तः जय भारत महाभारत। तत्र जय नाम भारतस्य एव किमस्ति श्लोकात्मकस्य भारतस्य नाम अस्ति जय। नाम जय स्तरे 8सहस्रश्लोकाः आसन्, अतः एव उत्तरं भवति जयः। विष्णुसहस्रनामस्तोत्रं कुत्र वर्तते? वयम् एतदपि जानीमः श्रीमद्भागवते न रामायणे न ब्रह्माण्डपुराणे न महाभारते विष्णुसहस्रनामस्तोत्रं वर्तते। उत्तरं महाभारते। अहिंसा परमो धर्मः इति कुत्र अस्ति? वयं जानीमः एतत् अहिंसा परमो धर्मः इति महाभारते अस्ति। उपनिषदि नास्ति, कालिकापुराणे नास्ति, रामायणे नास्ति। उत्तरं भवति महाभारतस्य शान्तिपर्वणि। महाभारतस्य शान्तिपर्वणि अहिंसा परमो धर्मः इति अस्ति। तर्हि अद्य एतावत्पर्यन्तमेव मित्राणि, पुनर्मिलामः। सर्वेभ्यो नमो नमः।